विद्याभ्यासस्तपो ज्ञानमिन्द्रियाणां च संयमः अहिंसा गुरुसेवा च निःश्रेयसकरं परम्। विद्याभ्यासिनः तपस्विनः च सहृदयाः समीक्षकाः। वार्तावली कार्यक्रमस्य नूतन श्रृंखलायाम् एतस्यां भवतां समीक्षामपि समादरम् इह अस्तु समभिवन्दनम्। कार्यक्रमे अद्यतन प्रवाचिका इयमहमस्मि लता उपस्थिता। ज्ञानेन्द्रियाणां संयमं समाश्रित्य स्वीय कार्येषु संलग्नेभ्यः दर्शकगणेभ्यः स्वकं प्रणतिपरं नमः प्रस्तौमि। अत्र उपस्थिता अहं नीतीश भारद्वाजः। दर्शकाः यथा जानन्ति एव भवन्तः यत् कस्याः अपि कार्यक्रमस्य शुभारम्भः मङ्गलप्रदेन सुवचनेन उत मङ्गलाचरणेन एव भवति इति भारतीया संस्कृतिः। वीक्षकाः आयान्तु तावत् अद्यतन कार्यक्रमस्य शुभारम्भे अपि सर्वादौ संस्कृतग्रन्थे समुद्रितम् एकं सम्प्रेरकं सुभाषितमेव शृण्वन्तु। श्रियः प्रदुग्धे विपदो रुणद्धि यशांसि सूते मलिनं प्रमार्ष्टि संस्कार शौचेन परं पुनीते शुद्धा हि बुद्धिः किल कामधेनुः। विद्या वास्तव में कामधेनु है जो संपत्ति प्रदान करती है, विपत्तियों को रोकती है, यश दिलाती है, अशुद्धता का नाश करती है और अपनी संस्कारमय पवित्रता से दूसरों को भी पवित्र करती है। Knowledge is the sacred Kamadhenu, a divine wellspring that bestows prosperity and glory. It purifies the mind, replacing all the impurities by timeless samskaras. नीतीश सूक्तिमेकां स्मरामि। गच्छन् पिपीलिको याति योजनानां शतैरपि अगच्छन् वैनतेयोऽपि पदमेकं न गच्छति। जानामि सूक्ति एषा सफलतार्जनाय समुत्सुकेभ्यः जनेभ्यः विना विरामं सततं संगमनं संचलनं हि उपदिशति। तावत् संसरति संसारे सदैव संचलतां कर्मलग्नानां जनानां कर्मरूपं हि द्रष्टुम् अस्ति विनिर्धारितः इह प्रस्तूयमानः च अस्माकम् अग्रिमः प्रवाही वार्ता प्रभागः। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्याम् अष्टलक्ष्मी महोत्सवस्य उद्घाटनं कृतवान्। अत्र महोत्सवे पूर्वोत्तर क्षेत्रस्य समेषामपि अष्टराज्यानाम् अद्भुता संस्कृतिः नयनगोचरी भवति। भारतं समागतः भूटानदेशस्य नरेशः जिग्मे खेसर नामग्याल वांगचुक इत्येषः प्रधानमन्त्रिणा मोदिना समं द्विपक्षीयाः वार्ताः कृतवान्। यात्रायाः उद्देश्यं द्वयोः देशयोः मध्ये सम्बन्धानां सुदृढीकरणम् आसीत्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः ऐषमः अन्ताराष्ट्रीय दिव्यांग जन दिवसावसरे नवदिल्ल्यां 33 जनेभ्यः संस्थाभ्यः च दिव्यांग जनानां सशक्तीकरणार्थं कार्याचरणाय राष्ट्रीय पुरस्कारान् प्रदत्तवती। कार्यक्रमः सामाजिक न्यायाधिकारिता मन्त्रालयाधीनेन दिव्यांग जन सशक्तीकरण विभागेन आयोजितः। महाराष्ट्र विधानसभायै भाजपेति दलेन वरिष्ठः नेता कालिदास कोलंबकरः अस्थायी अध्यक्षः नियुक्तः। मुख्यमंत्री फडणवीस इत्येषः उक्तवान् यत् डिसेम्बर मासस्य 9 दिनाङ्कात् पूर्वं भविष्यति मन्त्रिमण्डलस्य विस्तारः। बांग्लादेशे हिंदू समुदाये प्रवर्तमानं हिंसाधिकृत्यमालक्ष्य भारतपक्षतः कठोरः पदक्षेपः। विदेश सचिवः विक्रम मिस्रिः डिसेम्बर मासस्य 9 दिनाङ्के बांग्लादेशं गमिष्यति। अनेकेषु प्रकरणेषु तत्र भविष्यति चर्चा। सीरिया देशे विद्रोहिभिः कृतः 3 महानगरेषु अधिकारः अथ होम्स इति महानगरं यावत् प्राप्तुमपि सुदृढं सूचितं। तावत् भारतेन स्वीय नागरिकाः सीरिया देशस्य यात्रां न कर्तुं परामृष्टाः। अन्तरेकोनविंशतिवर्षदेशीयं भारतीय क्रिकेट दलम् एशिया कप इत्येतस्याः प्रतियोगितायाः अन्ते निर्णायके च चक्रे प्रवेशं प्राप्तवत्। तावत् अन्तरेकोनविंशतिवर्षदेशीयानाम् एशिया कप इत्येतस्याः प्रतियोगितायाः अन्त्ये निर्णायके च चक्रे भारतीयं दलं बांग्लादेश दलं सम्मुखीकुर्यात्। नीतीश वैदिकं संस्कृत वाङ्मयं भवतु लौकिकं संस्कृत साहित्यं वा सनातन विचारधारा सदैव आत्मना समं सकल संसार श्रेयः उपदिशति इति स्पष्टं हि भवति सिद्धम्। इदं हि कारणं संसार श्रेयः कामयमानं प्राचीनं पुनरपि नवीनं संस्कृत साहित्यं साम्प्रतमपि सकले संसारे सम्प्रसरति। न केवलम् एतदेव प्रत्युत संस्कृत साहित्येषु वर्णितानां महापुरुषाणां जीवनमपि अस्ति संसारोपकारकम् इत्यपि अधिदेशं वसतां संस्कृतप्रियाणां गतिविधयः स्पष्टं प्रकाशयन्ति।
वीक्षकाः, न हि केवलं कथनमात्रं हि एतत्, परं साम्प्रतं साक्षात् इह अवलोकयन्तु भारतीयसंस्कृतसंस्कृत्या वा कथं हि सन्ति प्रभाविताः आप्लाविताः च ब्राज़ील् देशस्थाः जनाः इति वृत्तविशेषमाध्यमेन एतेन। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तं वन्दे गुरुपरम्पराम्। सत्याहिंसादिभिः गुणैः संभृता विश्वबन्धुत्व शिक्षिका हि भारतीया संस्कृतिः। भारतीय संस्कृतेः मूलं च संस्कृतेन संस्कृतसाहित्येन वा अस्ति सबलं समादृतम्। विविध विद्यापूर्णेन संस्कृतेन उत भारतीय संस्कृत साहित्येन नूनं हि अस्ति अखिलमपि जगत् प्रभावितम् इति साक्षात् नयनगोचरीभूतं यदा नातिचिरमेव प्रधानमन्त्रिणः नरेन्द्रमोदिनः समक्षं ब्राज़ील् देशवासिनः युवानः सस्वरं शुद्धबुद्धकण्ठेन हि प्रदर्शितवन्तः वैदिकमन्त्रपाठम्। ब्राज़ील् देशे युवानः सन्तु ज्येष्ठाः वापि भारतीयां संस्कृतिं संस्कृतं च प्रति कथम् आकृष्टाः जायमानाः सन्ति इति तेषां संस्कृतकर्मप्रियत्वमेव परिभावयति। ब्राज़ील् देशे अबास्तपातलेन प्रत्यक्षरूपेण च वेदान्तपाठनं क्रियमाणं भवति। संक्षेपेण रामायणस्य सम्पूर्णकथां प्रस्तुतुं समर्पितवन्तः। वैदिकपरम्परायै कृतज्ञतायाः एकः क्रियात्मकः प्रदर्शनम्। तावत् ब्राज़ील् देशस्थाः जनाः भारतीयवाङ्मयस्य महत्त्वपूर्णं संस्कृतभाषायां च समुल्लिखितम् आदिकाव्यग्रन्थं रामायणम् अथ संस्कृतभाषां निजजीवने व्यवहरन्ति इति युवभिः संस्कृतभाषायां प्रदर्शितेन रामायणमञ्चनेन स्वयमेव दृष्टिगोचरी भवति। अहं ब्राज़ील् देशी, अहं विश्वविद्यालयां तिष्ठामि। अहं विश्वविद्यालयाः शिष्यः अस्मि। अहं वेदान्तं, संस्कृतं, गीतां च पठामि। संस्कृतं भाषया उत्तमं भवति। तावत् ब्राज़ील् देशे सविशेषं जायमानः अस्ति संस्कृतस्य अथ भारतीय संस्कृतेः अपि प्रचारः। एकं सन्देशं मम पार्श्वे अस्ति। वार्तावली कार्यक्रमम् उत्तमं भवति। भवद्भिः द्रष्टव्यः विश्वस्य जनाः संस्कृतं ज्ञातव्यः। मम संस्कृतं न शुद्धं भवति, न शुद्धम्। अहं ब्राज़ील् देशस्य जनः, परन्तु यदि अहं वदितुं शक्नोमि, भवान् अपि वदति। उदारचरितेन भारतीय संस्कृति समन्वितेन प्रतिष्ठाद्वयेन ब्राज़ील् देशवासिनः जायमानाः सन्ति, सम्प्रेरिताः, परिष्कृताः, संस्कृताः, लाभान्विताः इति अस्ति महान् प्रशंसनीयः प्रकल्पः। वार्तावली वृत्तं डीडी न्यूज़।
यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावत् रामायण कथा लोकेषु प्रचलिष्यति। स्मरति वा श्लोकमिमम्? आम्, ब्राजील देशे संस्कृतस्य रामायण कथायाः वा प्रसारं समीक्ष्य नूनं स्मरामि यत् भारतीया विचारधारा न तु भारते अपि तु समस्ते अपि लोके प्रचलति। सम्यक्। दर्शकाः, समस्त लोकानां सुखं कामयमाना सनातन विचारधारा उत भारतीय ज्ञान परंपरा वर्तमान काले अपि अधिविश्वं प्रसरति। अत्र संस्कृत विदुषां तपः हि अस्ति मूलम्। तत्तु सर्वे धीमन्तः जानन्ति एव। तावत् एतेषु एव भारतीय ज्ञान परंपरा पोषकेषु अन्यतमा अस्ति डॉक्टर कलापिनी अगस्तिः। वीक्षकाः, कार्यक्रमस्य अग्रिमे साक्षात्कार प्रभागे अद्य अस्माभिः सह विशेष संवादार्थम् उपस्थिता अस्ति एषा एव विदुषी नाम डॉक्टर कलापिनी अगस्तिः। आयान्तु अधुना भारतीय ज्ञान परंपराधृतम् अवलोकयन्तु विशेष संवादम् इमम्। प्रिय वीक्षकाः, अद्य अस्माभिः साकं साक्षात्काराय उपस्थिता अस्ति कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य भारतीय धर्म तत्वज्ञान संस्कृति संकायस्य अधिष्ठात्री अथ च भारतीय ज्ञान परंपरा केन्द्रस्य मुख्यान्वीक्षिका आचार्य कलापिनी अगस्तिवर्या। महोदये, वार्तावली कार्यक्रमे भवत्याः हार्दं स्वागतं करोमि। वार्तावल्याः सर्वेभ्यः प्रेक्षकेभ्यः नमो नमः। महोदये, भवती संस्कृत क्षेत्रे कार्यरता अस्ति। भवत्याः अध्ययनाध्यापन प्रवासः कीदृशः एतस्मिन् विषये आदौ ज्ञातुमिहे। महाराष्ट्र राज्यस्य यवत्माल मण्डले प्राप्तजन्माहम् आरम्भिकं शिक्षणं तत्रैव प्राप्तवती। संस्कृते तत्त्वज्ञाने च अभिरुचिः आसीत्। अतः कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये संस्कृत विषये आचार्य पदवीम् अधिगतवती। अस्मिन्नेव विश्वविद्यालये आचार्याणां मधुसूदन पेन्नावर्याणां मार्गदर्शने विद्यावारिधि पदवीम् अधिगत्य तत्रैव भारतीय दर्शन विभागे अध्यापनकार्ये नियुक्ता अस्मि। सम्प्रति अस्य विभागस्य विभागप्रमुखपदं तथा भारतीय धर्म तत्त्वज्ञान संस्कृति संकायस्य अधिष्ठातृत्वेन कार्यं करोमि। अस्मिन् विश्वविद्यालये 22 वर्षेभ्यः निरन्तरम् अध्ययन अध्यापन संशोधनादि कार्ये आत्मानं नियोज्य संस्कृत सेवां कुर्वन्ती अस्मि। महोदये, कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य भारतीय दर्शन विभागस्य अथ च भारतीय धर्म तत्वज्ञान संस्कृति संकायस्य वैशिष्ट्यं संस्कृत क्षेत्रे योगदान विषये च कृपया अस्मद्दर्शकान् बोधयतु। कवि कुलगुरु कालिदास संस्कृत विश्वविद्यालयः रामटेक क्षेत्रे महाराष्ट्र सर्वकारेण संस्थापितः संस्कृतस्य एक एव विश्वविद्यालयः। यह 25 वर्षेभ्यः संस्कृत भाषायाः भारतीय ज्ञान परंपरायाः समाजे प्रचाराय प्रसाराय च संलग्नः वर्तते। विश्वविद्यालये उपलब्धेषु 5 संकायेषु भारतीय धर्म तत्वज्ञान संस्कृति संकायः अन्यतमः। अस्मिन् संकाये भारतीय दर्शन विभागः, योग विज्ञान तथा समग्र स्वास्थ्य विभागः इति 2 विभागौ कार्यरतौ स्तः। मदीय संकाये कार्यरतस्य योग विज्ञानं तथा समग्र स्वास्थ्य विभागस्य किञ्चित् वैशिष्ट्यं प्रतिपादयितुम् अहम् उत्सहे। महाराष्ट्रे प्रप्रथमं योगशास्त्रे पदव्युत्तर पदवी अभ्यासक्रमः अस्मिन् विश्वविद्यालये आरब्धः। BA योगशास्त्रम्, MA योगशास्त्रम् तथा MSc योग विज्ञानम् इत्यादयः अभ्यासक्रमाः प्रचाल्यन्ते। विभागे अस्मिन् ऊर्जस्विनी नाम्ना समग्र स्वास्थ्य केन्द्रस्य सम्यक् क्रियान्वयनम् अभवत्। प्राकृतिक चिकित्सा प्रदानेन सामाजिक उत्तरदायित्वस्य सम्पादनेन सह विभागे अध्ययनरत छात्रेभ्यः प्राकृतिक चिकित्सा पद्धतेः शास्त्रानुगुणं प्रशिक्षणं प्रदीयते। महोदय, मम अग्रिमः प्रश्नः अस्ति यत् भारत प्रशासनस्य उच्च शिक्षा मन्त्रालयेन सम्पूर्ण भारते ऐक्य सेण्टर् इति भारतीय ज्ञान परंपरा केन्द्राणि स्थापितानि सन्ति। उच्च शिक्षा मन्त्रालयस्य भारतीय ज्ञान परंपरा विभागस्य प्रदत्त केन्द्राणाम् उद्देश्यं किम् इति श्रोतॄन् प्रतिपादयतु। भारतीय ज्ञान परंपरायाः महत्त्वं समाजे प्रतिष्ठापयितुं तथा संशोधनेन तस्याः गहनम् अध्ययनं कर्तुम् अवसरः कल्पनीयः इति धिया भारत सर्वकारस्य उच्च शिक्षा मन्त्रालयेन IKS डिविजन् इत्यस्य स्थापना कृता।
अस्मिन् उपक्रमे अयं मन्त्रालयः देशे विभिन्नेभ्यः शैक्षिकसंस्थाभ्यः IKS सेण्टर् प्रददाति। एतेषु केन्द्रेषु भारतीयज्ञानपरम्परायाः विविधानाम् अङ्गानां संशोधनम् एव प्रमुखम् उद्देशमस्ति। उच्चशिक्षामन्त्रालयस्य IKS डिविजन् द्वारा अस्य विश्वविद्यालयस्य भारतीयदर्शनविभागाय IKS सेण्टर् प्रदत्तं, यस्य प्रमुख प्रकल्पाधिकारित्वेन दायित्वम् अहं निर्वहामि। अस्मिन् केन्द्रे वर्षद्वये एकः महान् शोधप्रकल्पः अस्माभिः पूर्णतां नीतः, तच्च IKS डिविजन् निमित्तं समर्पितम्। विश्वविद्यालयस्य यूनां शोधछात्राणां सहकार्येण तन्त्रज्ञानस्य उपयोगान् कृत्वा अयं प्रकल्पः आहत्य 450 पृष्ठेषु 8 खण्डेषु पूर्णतां गतः। विश्वविद्यालयस्य संशोधकछात्राणाम् एकः गणः अहोरात्रं कार्यं कृत्वा प्रकल्पम् अमुं पूर्णतां नीतः। महोदय, विश्वविद्यालये भारतीय ज्ञान परंपरा केन्द्रान्तर्गतम् आचरितस्य अस्य महतः शोधप्रकल्पस्य उद्देश्यं तथा स्वरूपं कीदृशमस्ति? भारतीय ज्ञान परंपरायाम् अयं प्रकल्पः कथं साहाय्यभूतं भवति? एतद् विषयं किञ्चित् संक्षेपेण बोधयतु कृपया। भारतीय ज्ञानपरम्परायाः विविधानि स्रोत्रांसि भवन्ति, तेषु पाण्डुलिपीनां महत्त्वपूर्णम् अन्यतमं च स्थानं वर्तते। भारतीय प्राचीन ऋषीणां यद् ज्ञानं विभिन्नेषु शास्त्रेषु प्राप्यते तत् सर्वमपि पाण्डुलिपेषु निबद्धमस्ति। एतेषां पाण्डुलिपीनाम् अध्ययनेन शास्त्राणि रक्षन्ते, तद्गतं ज्ञानमपि शास्त्रमाध्यमेन अध्येतॄणां संशोधकानां च उपयोगाय भवति। प्रकल्पे अस्मिन् न्याय, वैशेषिक, सांख्य, पूर्वमीमांसा इति एतेषां शास्त्राणाम् उपलब्धानाम् आहत्य 31,000 पाण्डुलिपीनां परिचयात्मिका सूची निर्मिता। प्रकल्पोऽयं प्राचीनशास्त्रज्ञानस्य आधुनिकशास्त्रज्ञानेन सह संशोधनात्मकम् अध्ययनं कर्तुम् अवसरं प्रदाय बहुशाखीय अध्ययनस्य मार्गम् उद्घाटयति। तन्त्रज्ञानस्य उपयोगेन शोधप्रकल्पस्य अस्य फलितं समग्रे विश्वे ज्ञानपिपासूनां ज्ञानं वर्धयति, नास्ति अत्र संशयः। अस्य लौकिकप्रयोजनं पश्यामः चेत् छात्रेभ्यः, शोधछात्रेभ्यश्च पाण्डुलिपीनाम् अध्ययनपद्धतिः, तन्त्रज्ञानस्य उपयोगेन तासां संरक्षणोपायाः इत्यादि विषये प्रशिक्षणप्रदानम् अस्य शोधप्रकल्पस्य माध्यमेन सञ्जातम्। अस्य प्रकल्पस्य लौकिकं प्रयोजनं पश्यामः चेत् छात्रेभ्यः, शोधछात्रेभ्यश्च पाण्डुलिपीनाम् अध्ययनपद्धतिः, तन्त्रज्ञानस्य उपयोगेन तासां संरक्षणोपायाः इत्यादि विषये प्रशिक्षणप्रदानम् अस्य शोधप्रकल्पस्य माध्यमेन सञ्जातम्। विविधज्ञानशाखाभिः सम्बद्धानां पाण्डुलिपिगतानां विषयाणाम् अध्ययनेन बहूनां ज्ञानशाखानां विषये ज्ञानसम्पादनस्य, अध्ययनस्य च अवसरनिर्माणम् अनेन शोधप्रकल्पेन साधितम्। पाण्डुलिपीनां सूचीनिर्माणेन भारतस्य संस्कृतेः संरक्षणे योगदानम् अभवत्। अनेन भारतीयबौद्धिकतत्त्वानां वैश्विकी उपयोगिता साधिता वर्तते। तथा च पाण्डुलिपीषु विद्यमानेषु तथ्येषु विविधानां समस्यानां निराकरणोपायाः प्रतिपादिताः। तेषाम् अध्ययनेन समाजे सुव्यवस्था, स्थिरतायाः च स्थापने योगदानं करोति इयं सूची। महोदय, एतस्यां परियोजनान्तर्गतं सूचीपत्रनिर्माणकार्ये सम्पूर्णभारतात् प्रायः 31 पाण्डुलिपीनां वर्णानुक्रमेण सङ्कलनं विहितम्। एतस्मिन् महनीयकार्ये कानि सम्भावनानि समक्षमायातानि? अस्य शोधप्रकल्पस्य पूर्णतायै वर्षद्वयमेव कालावधिः निर्धारितः आसीत्। शोधशीर्षके प्रदत्तानां चतुर्णां शास्त्राणां सम्बद्धपाण्डुलिपीनां संख्या महती आसीत्। तस्मात् वर्षद्वयात्मके कालावधौ प्रकल्पस्य पूर्णता इति प्रथमम् आह्वानम् आसीत्। सम्बद्धपाण्डुलिपीनां प्रत्यक्षम् उपलब्धता सहज शक्या नासीत्, यतोहि पाण्डुलिपयः भारते विविधासु संस्थासु प्रत्यक्षं सूचीमाध्यमेन वा उपलब्धाः आसन्। तस्मात् क्वचित् तासां प्रत्यक्षम् उपलब्धता शक्या आसीत्, क्वचिच्च गौणस्रोतांसि उपयुज्य उपलब्धता शक्या आसीत्। अतः पाण्डुलिपीनाम् उपलब्धता विषये आह्वानम् आसीत्। विविधेभ्यः स्थानेभ्यः अधिगतानां पाण्डुलिपीनां तथ्येषु समानतायाः अभावः आसीत्। सर्वासामपि पाण्डुलिपीनां सूच्यां
तथ्यप्रदाने समानता आनयने महत्काठिन्यम् अनुभूतम्। सूचीकरणकार्ये कुशलानां तन्त्रज्ञानानाम् अभावः अपरम् आह्वानमासीत्। नूतनानां शोधसहायकानां प्रशिक्षणपुरस्सरं कार्यसम्पादनम् इति महत् आह्वानम्। पाण्डुलिपिषु प्रयुक्तानां विविधानां लिपीनां परिचयज्ञानस्य अभावः अन्यतमम् आह्वानम्। आहत्य 31,000 पाण्डुलिपीनां सूचीनिर्माणकार्यं कठिनतमं कार्यमासीत् खलु। तथापि शोधसहायकानां प्रशिक्षणं, तेषाम् अहोरात्रं श्रमदानं तथा च समाजहिताय कार्यसम्पादनमिति मनसि निधाय कठिनतममपि इदं कार्यं सफलतया समये पूर्णतां गतम्। महोदय, भवत्या अस्मत् कार्यक्रमाय समयः कल्पितः, तदर्थं वार्तावली दलपक्षतः दूरदर्शन परिवार पक्षतः अहं धन्यवाचांसि वितनोमि। धन्यवादाः। नमो नमः। प्रेरणाप्रदं साक्षात्कार विशेषं हि एतं श्रुत्वा समीक्षकाः नूनं हि भवेयुः लाभान्विताः। दर्शकाः अन्तं प्रति गच्छति कार्यक्रमे इदानीं सङ्गीतप्रसारणं तु प्रतीक्षन्ते एव भवन्तः इति धिया कार्यक्रमे अधुना अग्रे सरामः। अथ अग्रिमे एतस्मिन् संस्कृतसङ्गीतनिर्झरीक्रमे सुमधुरध्वनिना प्रसार्यमाणा लयबद्धा प्रस्तुतिः भवतां चित्तं नूनं हि रञ्जयेत् इति मन्ये। तावत् एहि प्रस्तूयते संस्कृतसङ्गीतनिर्झरी। सञ्चरतदरत् सुरामधुरध्वनि मुखरितमोहन वंशम् कलितदृगजल चञ्चलमौलि कपोल विलोल वदंसम् रासे हरिमिह विहित स्मरति मनोमम कृतपरिहासं रासे हरिमिह विहितविलासम् चन्द्रकचारुमयूरशिखण्ड कमण्डलवलयित केशम् धनुरनुरञ्जितमेधुरमुदित सुवेशम् रासे हरिमिह विहितविलासम्। संगीते निमग्नाः समीक्षकाः अद्यतने कार्यक्रमे अधुना अन्तं प्रति चलामः। समाप्ति घोषणायाः प्राक् परं कार्यक्रमविषये प्रतिक्रिया प्रेषणपरां महत्त्वपूर्णां सूचनां स्मारयामः। वीक्षकाः, कार्यक्रमस्य विषये अधोलिखिते संकेते निज प्रतिक्रिया प्रेषणं मा हि विस्मरन्तु अत्र भवन्तः। तावत् सरसं सरलं ज्ञानविज्ञानपोषकं च संस्कृतसाहित्यं वा सदैव समाश्रयन्तु, यतोहि अमृतं संस्कृतं मित्र सरसं सरलं वचः भाषासु महनीयं यद् ज्ञानविज्ञानपोषकम्। नमः सर्वेभ्यः। श्रीजयदेव